ॐ शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ एकं स्कन्दः प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यतन्यत् तन्वा वाचा धिया वा भजति बत जनक श्रुतदैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्ये यत्पराभयामपरिकलनतां निर्मल अपरिकलनतो सत्यै यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतै भूतेन्द्रियस्ते वपुरिति बहुश श्रूयते व्यासवाक्यम्। तत्स्वच्छद्वाद्यदच्छादितपरसुखाचिद्गर्भ निर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे निग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मलं ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाकुस्तदात्मा कस्मान्नो निष्कमलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्किरीयामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्वरूपं सत्वं धृत्वा दधासि त्वमपि त्वमहिमविद्भवा कुण्ठवैकुण्ठरूपं तत्ते प्रत्यग्रधाराधरललितकलायावली केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चित् सञ्चिन्तकानां वपुरनुकलये मारुतात् गारनाथ
कष्टा ते सृष्टिचेष्टा बहुतर भव खेदावः जीवभाजाम् इत्येवं पूर्वमालो लसितमजितं मया नैवमद्याभिजाने नो चेज्जीवाः कथौ वा मधुरतरमितं त्व तव त्वद त्वद्व त्वद्वपुश्चित्रसार्द्रं श्रोत्रैश्च पीत्वा परमरससुधाम्भोधि पूरेरमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफल पारिजातो हरे त्वं शुद्धन्तं शक्रवाटी द्रुममभिलषिति व्यर्थमर्तिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्तव विशेषात् ऐश्वर्याधीशनेतेन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वयुच्चैरारमन्ति प्रथमति मधुरे सेतना स्फीत भाग्याः त्वञ्चात्मा रामय एवेद्यतुल गुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजसंहारि वीर्यं विमलमपि यशो निःस्पृहैशोपगीतम् अङ्गासङ्गा सदा क्षीरमखिलविदसि न क्वापि ते सङ्गवार्ताः तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोषिषि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वितीयं दशकं भगवत् रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि हालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्टलयुगं गण्ठोत्वजं कण्ठोज्ज्वलत्कौस्तुभं त्वत्प्रूभौ वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गित श्रीमद्भागुततुष्कसङ्गतगदा शङ्कारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तन् कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योस्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोपाश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेन स्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापल्यवार्तोऽदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेऽप्यन् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेऽप्यस्मिन् अन्यदपि
प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। एवं भूतमनोज्ञतानवसुधा निश्यन्तसन्दोहनं त्वद्रूपं परचित्रसायमनमयं चेतोहरं शृण्वतां। सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गगत्वासि चिन्तत्यपि शीतबाष्प विस विस विसरैरानन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्तभिहितो योगः स योगत्वया कर्मज्ञानमयाधभृतोस्तमरो तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रेमममेव विश्वपूर्यशैर्लभ्या विश्वपुरुषैर्लभ्या रमावल्लभ। निष्कामन्नियतस्वधर्मचरणं यत्कर्म योगाभिधं तद्दूरेत्यफलैयदौपनिषदज्ञानोपलभ्यं पुनः। तत्पव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलानाश्चर्यनिर्यन्मला बोधे भक्तिपथेऽथवाप्युचित तामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चिदार्द्र द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारस त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती। सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रता धृततरं वातालयादीश्वर। इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये रमधिगत समधिगत सर्वाभिलषितान् गलत्क्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो गुरुदयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवस्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृतां मदीयक्लेशौघ्रप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरगिताः भवद्भक्ता मुक्ता सुखगतिमासक्ता
विदधते मुनिप्रौढारूढा जगति खलु गूढात्मा गतयः भवत्पादाम्भोजस्मरण विरुजो नारदमुखाः चरन्ति च स्वैरं सततपरिनिर्भात परचित् सदानन्दात्वैत प्रसर परिमग्नाः किमपरं भवद्भक्तिस् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलभरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दात्वैतं दिशति किमतः प्रार्थमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवे भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मयर्यासं द्रुपशमपीडापरिभवान् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसि परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ते च किमिदम् अकीर्तिस्थे मा भूत् वरदगदभारं प्रशमयन् भवद्भक्तोस्तं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुतिया दहन्तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तन् नतिनुतिनिषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च अथ द्वितीयं स्कन्दः कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनैयया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि च वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्या स्मगे भवतुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् हेम भवधङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुष्
सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् विजयेतु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजशुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च देवतैः प्रापितोरविपदं भवत्परगमोदवान् ध्रुवपदान्त मीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदगनोष्मर्नार्ध्यते ईयते भवतु पाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय इति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षिति पयोमहो निलत्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यविभो चिल्लीलारतिमेषित्वयि तदा निर्लीनतामायुयुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च द्विपरार्धकालविगता वीक्षां तिसृक्षात्मिकां बिभ्राणे त्वयि शुभे त्रिभुवनि भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदतुस्तस्याः सहायक्रियां
माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धित्वम सृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवोऽस्मिन् खलु निर्विकल्पमहिमत्युद्बुद्धो जीवोऽस्मिन् खलु निर्विकल्पमहिमत्युद्बोधन् निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोभिबहुलं सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविध तामासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यस्विनः वह्नीन्द्राच्युतमित्रकान् विदुविदिश श्रीरुद्रशारीरकान् धूमन्मानसबुद्धय हङ्कृति मिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगुणदशे जातस्तैजसतो दशेन्द्रियगणस्तत्ताम सांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनि त्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन् ततो मारुतं तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनाथाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुत गुणस्तत्त्वान्यमून्या विशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डव्यधाः अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समाः निर्बिन्दन्न कृताशदुर्दश जगद्रूपौ विराडाह्वयं साहस्रैकरपादमूर्धनिवहै निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिप समां त्रयस्व सर्वामयात् इति श्रीमन्नारायणीये विराट्पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनं विराट्देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य
पातालमीश तव पादतलौ विद्वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगन्मम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु पालं फालं विरस्तव समस्तवमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यै निबध्य वपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाग उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहम् पक्ष्माणि रात्रि दिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौदिशोष्वियुगलन्तव नासिके द्वे लोभत्रपे च भगवन्नदरोत्थरोष्ट्रौ तारागणश्च दशनाः शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्तव सिद्धादयस्वरगणामुख रन्ध्रमग्निः देवाभुजास्तनयुगन्तव धर्मदेवः उष्ठन् स्वधर्म इह देवमनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हत्युष्ट्र सैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनां जबाहुश्चारुरुयुग्मचरणं करुणाम्बुधेथे संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यसरित् समुदयस्तरवश्च रोम जियादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट् देहस्य जगदात्मवर्णनं चेत् नाम षष्ठं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं तृतीयं स्कन्धः सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं
या शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नानास्य सृक्षा रसः सोऽयं विश्वविसर्गदत्तहृदयं सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगत्तां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रव श्रुतिसुखाङ्कुर्वस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शित वानसि स्वनिलयौ वैकुण्ठमेघाद्भुतम् माया यत्र कदापि नो विकृते पाते जगद्भयो बहिः शोकक्रोधविमोगसात्त्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्द्रजरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूप विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा श्यामावदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तः सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैर्बिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकला लक्ष्मी कुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदौ देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं बास्वस्कोटिलसत्किरीटकटकात्याकल्पदीपाकृतिः श्रीवत्साङ्गितमात्र कौस्तुभमणिच्छायारुणां कारणं विश्वेशान्तपरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचिचक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसितल्सन्ध्यप्रसन्नाननम् राजत्कम्बुकधारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमः कमल भूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य निरतां
नितराङ्चित्तगूढस्वयं सृष्टौ तं समुदयस्य भगवन्नुल्लासयोल्लाघथाम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्तवत् एवाप्यदेवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषाञ्च परायुगान्तु प्राग्ब्रह्मकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चदशाशब्दमधुना स्ववयोर्धरूपम् एकं परार्धमाति एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चात् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति चत्वज्जठरं समीयुः तदेधमे कार्णवसाम विश्वम् तवैव वेशे तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगगणाञ्च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीयते विधीये कालाख्यशक्तिप्रथमप्रबुदधा प्रबोधय त्वां किल विश्वनाथ विबुध्य चत्वञ्जल गर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिम् तदेतदम्भोरुगकुड्मलन्ते कळेभरात्तोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलन्य कृंस्तत् स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्य पत्रे निरताव विचित्रे तस्मिन् भवेद्धीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत्
स्वयं प्रबुद्धधा वेद राशिः। ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चित् किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेप्यरूपं मुकलायमानम् तदेतद्दम्भोरुगकुड्मलन्ते कळेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्पुल्य पत्रे नितरा विचित्रे तस्मिन् भवेत् वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेद राशिः। अस्मिन् परात्मन्ननुपात्मकल्पे द्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं नवमं दशकं जगत्सृष्टिवर्णनं स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विवितमम्बुधा उदितमित्यनालोकयन् तदीक्षणा कुतूकः ततीक्षणा कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदतां मगात् विगस दृष्टयम्बुजाम् महार्णवविधूर्णितं कमलमेव तत्केवलं विलोक्य तद्रु विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विवितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृता निश्चय स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमति मोहनन् न तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रवस्य शतवस्तरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्णा एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोलसत् प्रबोध विशदीकृत स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगाभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुग्मणि स्फुरितमेकलं सुपरीवीतपीताम्बरं कलाय कुसुमप्रभं गलतल्लोलसत्कौस्तुभं वपुस्तदयी भावये कमल जन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते
हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः कुरुष्व दियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णितस्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाण मदनुग्रहं गृहाणमदनुग्रहं कुरु तपश्च भूयो विदे भवद्व किल साधनि मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदितचेतसौ वेधसं शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बल भवद्बलविजृम्भित पवनपातसि जीपितवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्तितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थानूनि भूर्गमयानि तथा तिरश्चां जातिं मनुष्यनिवहानपि देव भेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्टा अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्धाम तामसपदार्थविधान धूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्ध तोस्य भ्रूमध्यतो जनि मृडो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत्याधौ रुरोध किल तेन सा रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्गः सम्पूर्णमाणा भुवनत्रय भीतचेताः मा प्रजा सृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवधीरितात्मा
तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः कृत्सुमुनिः पुलस्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्जन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्न जानन गणाश्च चतुरान् नोऽसौ कुर्वन्न जानन गणाश्चतुरान् नोऽसौ पुत्रेषु तेषु विनिधाय ससर्ग वृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु त्वद्भ्याम् स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यै अनेकवापि मणिमन्दिरेश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृशून् भवनन् विविशून् ध्वास्तौ जयस्थान् विजयोऽप्यरुन्धामम् तेषाञ्च चित्ते पदमापकोपः सर्वं भवेत् प्रेरणयैव भूमन् वैकुण्ठलोकानुचित प्रचेष्टौ कष्टौ युवान् दैत्य गतिं भजेतम् इति प्रशप्तौ भवताश्रयौथौ हरिस्मृतिर्नोस्तिवति हरिस्मृतिर्नोर्स्तिवति नेम तुस्तान् तदेतदाज्ञाय भवान् वाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सर्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौथौ संरम्भयोगेन भवैस्त्रिभिर्मां संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्युपगताः
भृत्यात् कृपण्य गाद्धीः त्वदीयभृत्यावथ काश्यपात्थौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः विर्किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषान्यरुन्धान्निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्त वैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचारगर्भाद् विनदनगधावान् ततो जलेशात् स दृशां भवन्तम् निशम्य प्रभाम गवेषयं स्वां भक्तैक दृश्यस कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वादशदशकं वराहवतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापचरणं भवदङ्घ्रि सेवा तुष्टाशयं मुनिजनैः सह सत्य लोके कष्टं प्रजा सृजति मय्यवर्णिनिमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येव मेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्य पिबं पुरस्तात् अद्यापि मज्जति मही किमं करोमि इत्थन्त्वधङ्घ्रियुगलं शरणैयतोऽस्य नासापुटात् सम्भवः शिशुलोकोलरूपी अङ्गुष्टमात्र वपुरुत् अङ्गुष्टमात्र वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भि सदृशः समजृम्भतास्म त्वम् अभ्रे तथा विदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात्सः सूनुभिस्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेज्जितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्तथाः सत्यस्थिताश्च मुनयो
नुनुभुर्भवन्तं सत्यस्थिताश्च मुनयो नुनुभुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरगोणः प्रोक्षिप्तवालधिरवाङ्मुख घोरगोणः तूर्णप्रदीर्ण जलदः परिधूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नव ते त्वम् अन्तर्जलन् तदनु सङ्कुल नक्रचक्रं भ्राम्यति भ्राम्यतिमिङ्गिलकुलं खलु शोर्मिमालम् आविश्य भीष्ण रवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशिताञ्जटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधासलीलम् अभ्युद्धर अभ्यु अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलाञ्जले धेरुदञ्चन् क्रीडावरागवपुरीश्वर पाहि रोहात् इति श्रीमन्नारायणीये वराह अवतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरदभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचेनन्दन् धनुञ्जमपि निन्दस्त्वबलम् समायावि विष्णुर्हरति भवतीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति च मुनिना दर्शितपतः भवन्तं सम्प्राप प्रापद्धरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन् दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविदौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः
वियुद्धेन क्रीडन् घटघट रवोदृष्टवियता रणालोकौत्सुक्यान् रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्यासन्ध्यात् प्रथममिति धारा जगदिशे गधोन्मर्दे तस्मिन् स्थव खलु गता यान् दितिभुवः गदाघाता भूमौ गदा घाताद् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन् दनुजकुल निर्मूलनचरणम् बहुस्मेरास्यस्त्वन् दनुजकुल निर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुष्टंस्त्वां समतनोत् चलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघन रोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिर्विघ्नन्तमसुरम् गरिष्ठाभिर्मुष्टिप्रहृतिभिर्विघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रात् पतदृशिभिः श्लाघित हतिः तदा त्वामुद्धाम प्रमथभर विद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुन्वन्नध्वरतनुं मुनीन्द्रासान्द्राभिस्तुतु स्तुति मुनीन्द्रासान्द्राभिस्तुतिभिरनु मुनीन्द्रासान्द्राभिस्तुतिभिरनुमन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि धृतं चतुर्होतारोङ्घ्रौ सुघ्रपि वदने चोदरैडा गृहाजिह्वायन्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखैर्मोदितमनाः मयि यस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारि मधुरिपो निरुन्ध्यारोगं मे सकलं बिभिवात सकलं निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोत्पाख्यानम्
समनुस्मृततावकाङ्घ्रियुग्मः समनु समनु पङ्कज सम्भवाङ्म वाङ्गजन्मा समनु पङ्कज सम्भवाङ्गजन्मा विजमन्तरमन्तरायहीनं चरितन्ते कथयन सुकन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्चाय भवस्तदीयवाचा धृतसर्गरसो निसर्गस्मयम् भगवंस्तवाम्बुयुतं समाशिषेवे भगवंस्तवामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोज पाणिपद्मम् असितोल्लसिताननौ विभो वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दाय तां न वापि पुत्री मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलञ्च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दम मागतिप्रतीक्षम् मानुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढ शुश्रूषणाया दतौ प्रसादम् स पुनस्तवधुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो न वाप्मा व्यहरद्वेव पतेषु देवहूत्या शतवर्षमथव्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृतवज्जन नोत्सुकोऽन्यवात्सीत् निजभर्तृकिरा भवन्निषेवा निरतायमथ देवहूत्याम् कपिलस्त्वमजायथा जनानां पतयिष्यन् परमात्म तत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशान् जनन्यै कपिलात्मकवायुमन्दिरेश कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम 14 दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं 15 दशकं कपिलोपदेशः। प्रकृति महदहङ्गाराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या
तनुरुति त्वं देवहूत्यैन्यगादीः मतिरिह गुणसक्ता बन्धकृतोष्वसक्ता त्वमृत हृदपरुन्ते भक्तियोगस्तु शक्तिम् महतनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिमहदहङ्गाराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगणगुणैर्घनोच्यते पुरुषोऽयं यति तु सजति तस्यां तद गुणांस्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपात्तैरारसनाद्यैर्मदङ्गं गरुडसमाधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेत्तानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपात्तौ रासनाद्यैर्मदङ्गरुडसमाधिरूढन् दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोगप्रख्य चिन्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्चितार्थे कुटुम्बं प्रतिदिनमनुष्पुष्णान् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधपीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणायाजि धार्मिको यो गृहस्थः स च निपति काले दक्षिणाद्वोपगामी मयि निहितमहाकां कर्म तु पदार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मयि निहितम कामं कर्म दूत्पदार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितं देव्यान् देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे योगदीक्षायां परम किमु बहूत्या
त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुभुवनपुरेश त्वयैयुपाधस्तव भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायण किल किल गुरो भगवन्नमस्ते।